ममो पार्थ समस्त दुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं शुभे शोभने मुहूर्ते अद्य ब्रह्मण द्वितीयं परार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतकण्ठे मेरो दक्षिणे पार्श्वे सहाब्दे अस्मिन् वर्धमाने व्यावहारिके प्रभवादिषष्ठिसंवत्सराणां मध्ये क्रोधिनाम संवत्सरे उत्तरायणे वसन्तऋतौ वैशाखमासे कृष्णपक्षे द्वादशीतिथौ सोमवासरयुक्तायाम् अश्विनी नक्षत्रयुक्तायां सिद्धयोगे कौलवकरणे विशेषेण वशिष्ठायाम् अस्यां शुभतिथौ श्रीनारायणप्रीत्यर्थम् अस्माकं सहकुटुम्बानां क्षेम धैर्य वीर्य विजय आयुर् आरोग्य अस्य ऐश्वर्य अभिवृद्ध्यर्थं समस्तमङ्गलावाप्यर्थं समस्तदुरितोपशान्त्यर्थं धर्मार्थ काम मोक्ष चतुर्विध पुरुषार्थ सिद्ध्यर्थं यावत् शक्ति ध्यान आवाहनादि पूजां करिष्ये।